सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः सर्ववर्णगताः सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः